यथा हतोमयोदाभौ येन तदा श्रियः येनत्मा ईतदा सत्त्वविक्रमं सागतन्ननः श्रीशिरोवादम् इति तत्त्वेन तत्कण्डलबन्धन यथा मदरादिस्थानेन ज्ञापितो गोपदेशितं सहारिकरुडारुडः प्रागतदजपुरमेव गिरिदुर्गे षष्ठदुर्गे जलाङ्गन्यैन्दुर्गमं मुरपासा इतरे घोरे निर्णयी सर्वतापितं पदयान्निर्विविधात्रिंशतदुर्गाणि सायकैः सक्रियनाभिं जलं वायुं मुरपासंस्तदाचिनादिनयन्त्राणि हृदयानि मनसिनं नाकरकरया कुर्या निर्विविधगदाधरः पाञ्चजन्यतनिं श्रुता दिगन्तसङ्गीषणं शूरः शयन उत्तस्थौ दैत्यः पद्मशिराधरः त्रिशूलमुद्यमसुदुर्निरीक्षणो दिगन्तसूर्यनगरोतिरुल्वनः ततस्त्रिलोकीमिव पद्मविर्मुखै रवद्राक्षसुतं शतोरगः आदित्यशूलं तरसागरदुमते निरसभगे जनदंशबद्धलिः तरोदशी सर्वदिशोत्तरं महानापूरेणन्दपटाः मामृणदं तदा वरदवैद्यशिकं करोमते हरिशराभ्यमभिनत्रयोदशा भोगेषु तं चापि शरीरताटे तस्मै गतां सोऽभिरुषाभिमञ्जत तामापठन्तिं करया गदामृति गदाग्रजोनि विविधे सहस्रदा उद्यमबाहो न विधावतोदितः श्रीरां श्रीचक्रेण जहारलीलया यशुपवातं वसितृत्यशीर्षो नैवेद्यश्रीम्भूत्रिविन्द्रतीर्दशा तस्यात्मजः सप्तविशुर्वधातुराः प्रतिक्रियामर्षदिशा समुद्गताः अमृन्तरिक्षाश्रवणो विवाहवसुर्नमस्मरणरुणस्य सप्तमः विशम्बरश्रितसमोमहिं मृदे कामप्रयुक्ता नीरगणुधृता यदाः प्राणितदा सार्धस्वरानसिन्कदाः सप्तश्रीशूलान् निधिते विकुर्वणाः तत्सभूतं भगवान् समार्गणे ओ गभीरदृशसगर्तः तानपीठमुद्याननयदयमध्ययं कृतशुल्भुजान् विवर्मणः स्वानीगवानदुतचक्रसायकै तथा निरस्तं नरगोधरासुतः चतुर्मार्षणास्त्रवन्मदे गदे पयोधि प्रभुकरिनिराक्रमद विश्वासवायं गरुडो परिस्थितं सूर्यो परिषत्सप्रतिघनं यथा इदं च तस्मै व्यजितशतकिनीं राष्ट्र सर्वे युगपत्स्मभिभ्यदुः तद्भौमसैन्यं भगवान् गदागतो विचित्रगाधे निशिते श्रीमगैः निकृतबाहो ऋषिरोधविग्रहं सकारतर्हे वहता स्वकुञ्जरम् यानि योगैः प्रयुक्तानि शस्त्रास्त्राणि गुरुवः अरिष्टन्यतिनुत्तिष्णैः शरेरेकैकशस्त्रीभिः योयमानसुवर्णेन पक्षाबन्धिनतगलान् परदुमतः न्यमानः कुन्दपक्षनगजः पुरमिव विषन्नार्धमरको युद्धयुद्धं कृत्वा विद्रहितं सैन्यं गरुडेनार्जितं स्वगम् हम भावमतावत सत्यापद्रमनियतोजलः आगम्बतया विद्रुमालः कैकविवः कुलभवजुतम हन्तुमादते विशतुद्यमः अभिसर्गः कुलमेव नरसस्य शिरोहरिः अमारद्रजस्य क्षतेन शिरनेमिना कुण्डलं सारुकिरीटभूषणं वभो पृथिव्यं पविनं समुज्ज्वलत् आमेति सावित्र्यशयश्रीशरा मानेन मुकुन्दं किरणन्तरीणिरे ततस्सुभुः कृष्णमुपेतकुण्डले तत्रजाम्बूनगरत्नवासरे सवैदयन्ता वनमालया भजतौ आतीतसंसत्रमतो महामणिम् आस्तोष्यदेवापरिष्येतुं देवीदेवपराचिनं नान्दतिमन्यतानादनं प्रकृतिः प्रमणयादिया समीरुवाच नमस्ते देवदेवी विश्वसनुपरकराधरम् अग्रेषु प्रातरूपाय परमात्मनमस्ते नमः मंगलनामाय नमः मंगलमालिने नमः मंगलनिराय नमस्ते मंगलाङ्ग्रे नमो भगवती तुभ्यं वासुदेवाय विष्णवे पुरुषाय नीराय पूर्णबोधाय ते नमः अनायतनेत्रे च ब्रह्मणेन सत्ये परापरात्मबोधात्मं परमात्मं नमस्ते हम वैशिष्टेषु रथपुत्रकं प्रभो तमोतिरोनिरोधाय द्विसस्य सम्प्रदः स्थानाय सप्तं जगतो जगत्पते कालः प्रधानं पुरुषो भवान्तरः अहं पयोतोतिरथानिलो नरो आदराणि देवा मनेन्द्रियाणि कर्दमानि त्रिकिलं चराचरं वयद्वितीये भगवन्नयं मम सन्मदयं तव पादमङ्गलं इतः प्रपन्नातिहरोपशान्तितः तत्कालयनं गुरुहस्तपङ्कजं यदश्रमस्या किलकल्मशापम् श्रीजगवाद इति भवादितो भगवान् भक्तिनं दया तथा वयं भवतीनं राजस्य सकलभक्तिमत् तत्राजनकन्यानं तत्शास्त्रादिराजितं ममादिदानं विक्रम राजसकदिदेयि अमृतविषयेतिविदं निवेदः मनसपविदे विक्रम पतिन्दैव प्रसादितं उयासतिरयमयं प्रातपदनमोदनं इति सर्वाः तदकृष्णेन भावेन हृदयं ततो काहेन दानमतिं समृष्टकृतमरा नारायणेन महापुरुषेण तथास्वं द्रविणं महत् ऐरावतपुरे भास्कर तत्रसुन्दान्तरसिनः आनराक्षसुलभ सत्यं देशयं मातुकेशव अतः भवनं प्रदादिते जगन्नरे इन्द्रेण जयेन्द्राण दुसभ्य त्वरितो गायनिर्वाचन पार्यं करोमि आरुगशरण विवरण रेदिक्योपायन प्राणयतपुरं भावितः सदरामयः दिव्यज्ञानोपदोवनः अन्मकुटुभ्रमरः स्वर्गः तदगन्धा सबलम्बटाः या च आन्यमगिरितकोटिभिः आरोप्रसन्नतिसमप्रसादनं यदा प्रयतेन विक्रियते वः अहोचराणां तदमोदगाटनं
आको मुद्रेकेषु नानगारितदाभ्यः यदोपयेवे भगवान् तावद्रुपधरो व्ययः एषु दासा मनःपय्यतारिकर्त्रिन् एतत्सम्यादिशयप्रवचितः येनेरमाद्रिनिजगामसम्प्लुतो यदेतरोगाढगमेदिकासरम् वित्तं रमापतिमवाप्यवतिन्द्रियाता रमादेव न विदुपदतिं यदीयाम् ये दुर्मुदा वीरतवेदितया नराग आशावलोकनवसङ्गमदर्पलज्जाः चतुर्गमासनवराहनपादचौच आम्बूलविश्रमणकुटिजनगन्धमाल्यैः येषप्रसारशयन स्नपनोपहार्ये दासी सदा हविरिभो विदधुस्वरास्यम् जयश्री महापुराणे पारसंहितां दशमस्कन्धे उत्तरार्धे आदिजातहारणमार्गवधो नाम एकोनशतितमोऽध्यायः श्रीहरये नमः। गोविन्दाय मुरारे नारायण वासुदेव अनंत वैकुंठ मुकुंद कृष्ण गोविंद दामोदर माधवी भक्तवत्सल भगवान को जय। अतः शतितमोऽध्यायः श्रीशुकवाच।